श्री गुरु पादुका स्तोत्रम। श्री गणेशाय नमः। अनंत संसार समुद्र तार नौकायिताभ्यां गुरु भक्तिदाभ्यां वैराग्य साम्राज्यत पूजनाभ्यां नमो नमः श्री गुरु पादुकाभ्यां। कवित्ववाराशि निशाकराभ्यां दौर्भाग्यदावा बुद्धमालिकाभ्यां दूरीकृतानम्रविपत्तिताभ्यां नमो नमः श्री गुरुपादुकाभ्यां। नताययोः श्री पतितां समीयो कदाचिदप्याशु दरिद्रवर्या मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्री गुरुपादुकाभ्यां। नालीकनिकाशपदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टतिप्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां। द्विपालिमौलि ब्रजरत्नकान्ति सरिद्विराजशकन्यकाभ्यां नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्री गुरुपादुकाभ्यां। पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाड्याब्धिसंशोषणवाढवाभ्यां नमो नमः श्री गुरुपादुकाभ्यां। समाधिषट्कप्रदवैभवाभ्यां समाधिदान व्रतदीक्षिताभ्यां रमाध्वाङ्घ्रि स्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां। स्वार्चापराणामखिलेष्टदाभ्यां स्वाहा सहायाक्ष दुरन्दराभ्यां स्वान्ताच भाव प्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्यां। कामादिसर्प ब्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां। अनंत संसार समुद्र तार नौकायिताभ्यां गुरु भक्तिदाभ्यां वैराग्य साम्राज्यत पूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्यां। कवित्ववाराशि निशाकराभ्यां दौर्भाग्यदावा बुद्धमालिकाभ्यां दूरीकृतानम्रविपत्तिताभ्यां नमो नमः श्री गुरुपादुकाभ्यां। नताययोः श्री पतितां समीयो कदाचिदप्याशु दरिद्रवर्या मूकाश्च वाचस्पतितां
हिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नालीकनिकाशपदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टतिप्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नृपालिमौलि ब्रजरत्नकान्ति सरिद्विराजशकन्यकाभ्यां नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्री गुरुपादुकाभ्याम् पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाड्याब्धिसंशोषणवाढवाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् समाधिषट्कप्रदवैभवाभ्यां समाधिदान व्रतदीक्षिताभ्यां रमाद्वाङ्घ्रि स्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् स्वार्चापराणामखिलेष्टदाभ्यां स्वाहा सहायाक्षदुरन्दराभ्यां स्वान्ताच भावप्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् कामादिसर्प व्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् आनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्यसम्राज्यत्पूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् कवित्ववाराशिनिशाकराभ्यां दौर्भाग्यदावा बुद्धमालिकाभ्यां दूरीकृतानम्रविपत्तिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नताययोः श्री पतितां समीयो कदाचिदप्याशु दरिद्रवर्याः मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नालीकनिकाशपदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टतिप्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नृपालिमौलि ब्रजरत्नकान्ति सरिद्विराजशकन्यकाभ्यां नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्री गुरुपादुकाभ्याम् पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वरा
संशोषणवाढवाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् समाधिषट्क प्रदवैभवाभ्यां समाधिदान व्रतदीक्षिताभ्यां रमाध्वाङ्घ्रि स्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् स्वार्चापराणामखिलेष्टदाभ्यां स्वाहा सहायाक्ष दुरन्दराभ्यां स्वान्ताच भाव प्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् कामादिसर्प व्रजगारुडाभ्यां विवेक वैराग्यनिधि प्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् आनन्त संसार समुद्रतार नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्यसाम्राज्यत पूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् कवित्ववाराशिनिशाकराभ्यां दौर्भाग्यदावा बुद्धमालिकाभ्यां दूरीकृतानम्रविपत्तिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नताययोः श्री पतितां समीयो कदाचिदप्याशु दरिद्रवर्याः मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नालीकनिकाशपदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टतिप्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नृपालिमौलि ब्रजरत्नकान्ति सरिद्विराजशकन्यकाभ्यां नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्री गुरुपादुकाभ्याम् पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाड्याब्धिसंशोषणवाढवाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् समाधिषट्क प्रदवैभवाभ्यां समाधिदान व्रतदीक्षिताभ्यां रमाध्वाङ्घ्रि स्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् स्वार्चापराणामखिलेष्टदाभ्यां स्वाहा सहायाक्ष दुरन्दराभ्यां स्वान्ताच भाव प्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् कामादिसर्प व्रजगारुडाभ्यां विवेक वैराग्यनिधि प्रदाभ्यां
धृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् आनंत संसार समुद्रतार नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्य साम्राज्यत पूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् कवित्ववाराशिनिशाकराभ्यां दौर्भाग्यदावा बुद्धमालिकाभ्यां दूरीकृतानम्रविपत्तिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नताययोः श्री पतितां समीयो कदाचिदप्याशु दरिद्रवर्या मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नालीकनिकाशपदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टतिप्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नृपालिमौलि ब्रजरत्नकान्ति सरिद्विराजशकन्यकाभ्यां नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्री गुरुपादुकाभ्याम् पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाड्याब्धिसंशोषणवाढवाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् समाधिषट्कप्रदवैभवाभ्यां समाधिदान व्रतदीक्षिताभ्यां रमाध्वाङ्घ्रि स्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् स्वार्चापराणामखिलेष्टदाभ्यां स्वाहा सहायाक्षदुरन्दराभ्यां स्वान्ताच भावप्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् कामादिसर्प ब्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् आनंत संसार समुद्रतार नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्य साम्राज्यत पूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् कवित्ववाराशिनिशाकराभ्यां दौर्भाग्यदावा बुद्धमालिकाभ्यां दूरीकृतानम्रविपत्तिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नताययोः श्री पतितां समीयो कदाचिदप्याशु दरिद्रवर्या मूका
नमो नमः श्री गुरुपादुकाभ्याम् नालीकनिकाशपदाहृताभ्याम् नानाविमोहादिनिवारिकाभ्याम् नमज्जनाभीष्टतिप्रदाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् नृपालिमौलि ब्रजरत्नकान्ति सरिद्विराजशकन्यकाभ्याम् नृपद्वदाभ्याम् नतलोकपङ्क्तेः नमो नमः श्री गुरुपादुकाभ्याम् पापान्धकारार्कपरम्पराभ्याम् तापत्रयाहीन्द्रखगेश्वराभ्याम् जाड्याब्दिशंशोषणवाढवाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् समाधिषट्कप्रदवैभवाभ्याम् समाधिदान व्रतदीक्षिताभ्याम् रमाध्वाङ्घ्रि स्थिरभक्तिदाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् स्वार्चापराणामखिलेष्टदाभ्याम् स्वाहा सहायाक्षदुरन्दराभ्याम् स्वान्ताच भावप्रदपूजनाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् कामादिसर्प व्रजगारुडाभ्याम् विवेकवैराग्यनिधिप्रदाभ्याम् बोधप्रदाभ्याम् धृतमोक्षदाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् आनन्तसंसारसमुद्रतार नौकायिताभ्याम् गुरुभक्तिदाभ्याम् वैराग्यसम्राज्यत्पूजनाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् कवित्ववाराशिनिशाकराभ्याम् दौर्भाग्यदावा बुद्धमालिकाभ्याम् दूरीकृतानम्रविपत्तिताभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् नताययोः श्री पतितां समीयो कदाचिदप्याशु दरिद्रवर्याः मूकाश्च वाचस्पतितां हिताभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् नालीकनिकाशपदाहृताभ्याम् नानाविमोहादिनिवारिकाभ्याम् नमज्जनाभीष्टतिप्रदाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् नृपालिमौलि ब्रजरत्नकान्ति सरिद्विराजशकन्यकाभ्याम् नृपद्वदाभ्याम् नतलोकपङ्क्तेः नमो नमः श्री गुरुपादुकाभ्याम् पापान्धकारार्कपरम्पराभ्याम् तापत्रयाहीन्द्रख
खगेश्वराभ्यां जाड्याब्धिशंशोषन्वाढवाभ्यां नमो नमः श्री गुरुपादुकाभ्यां शमादिषट्क प्रदवैभवाभ्यां समाधिदान व्रतदीक्षिताभ्यां रमाध्वाङ्घ्रि स्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां स्वार्चापराणामखिलेष्टदाभ्यां स्वाहा सहायाक्ष दुरन्दराभ्यां स्वान्ताच भाव प्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्यां कामादिसर्प व्रजगारुडाभ्यां विवेक वैराग्यनिधि प्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां आनन्त संसार समुद्रतार नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्य सम्राज्यत पूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्यां कवित्ववाराशिनिशाकराभ्यां दौर्भाग्यदावा बुद्धमालिकाभ्यां दूरीकृतानम्रविपत्तिताभ्यां नमो नमः श्री गुरुपादुकाभ्यां नताययोः श्री पतितां समीयो कदाचिदप्याशु दरिद्रवर्याः मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्री गुरुपादुकाभ्यां नालीकनिकाशपदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टतिप्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नृपालिमौलि ब्रजरत्नकान्ति सरिद्विराजशकन्यकाभ्यां नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्री गुरुपादुकाभ्यां पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाड्याब्धिशंशोषन्वाढवाभ्यां नमो नमः श्री गुरुपादुकाभ्यां शमादिषट्क प्रदवैभवाभ्यां समाधिदान व्रतदीक्षिताभ्यां रमाध्वाङ्घ्रि स्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां स्वार्चापराणामखिलेष्टदाभ्यां स्वाहा सहायाक्ष दुरन्दराभ्यां स्वान्ताच भाव प्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्यां कामादिसर्प व्रजगारुडाभ्यां
विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् आनंत संसार समुद्रतार नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्य साम्राज्यत पूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् कवित्ववाराशिनिशाकराभ्यां दौर्भाग्यदावा बुद्धमालिकाभ्यां दूरीकृतानम्रविपत्तिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नताययोः श्री पतितां समीयो कदाचिदप्याशु दरिद्रवर्या मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नालीकनिकाशपदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टतिप्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नृपालिमौलि ब्रजरत्नकान्ति सरिद्विराजशकन्यकाभ्यां नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्री गुरुपादुकाभ्याम् पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाड्याब्धिसंशोषणवाढवाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् समाधिषट्कप्रदवैभवाभ्यां समाधिदान व्रतदीक्षिताभ्यां रमाध्वाङ्घ्रि स्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् स्वार्चापराणामखिलेष्टदाभ्यां स्वाहा सहायाक्षदुरन्दराभ्यां स्वान्ताच भावप्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् कामादिसर्प ब्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् आनंत संसार समुद्रतार नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्य साम्राज्यत पूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् कवित्ववाराशिनिशाकराभ्यां दौर्भाग्यदावा बुद्धमालिकाभ्यां दूरीकृतानम्रविपत्तिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नताययोः श्री
पतितां समीयो कदाचिदप्याशु दरिद्रवर्याः मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नालीकनिकाशपदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टतिप्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नृपालिमौलि ब्रजरत्नकान्ति सरिद्विराजशकन्यकाभ्यां नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्री गुरुपादुकाभ्याम् पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाड्याब्धिसंशोषणवाढवाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् समाधिषट्कप्रदवैभवाभ्यां समाधिदान व्रतदीक्षिताभ्यां रमाद्वाङ्घ्रि स्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् स्वार्चापराणामखिलेष्टदाभ्यां स्वाहा सहायाक्षदुरन्दराभ्यां स्वान्ताच भावप्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् कामादिसर्प व्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् आनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्यसाम्राज्यपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् कवित्ववाराशिनिशाकराभ्यां दौर्भाग्यदावा बुद्धमालिकाभ्यां दूरीकृतानम्रविपत्तिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नताययोः श्री पतितां समीयो कदाचिदप्याशु दरिद्रवर्याः मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नालीकनिकाशपदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टतिप्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नृपालिमौलि ब्रजरत्नकान्ति सरिद्विराजशकन्यकाभ्यां नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्री गुरुपादुकाभ्याम्
परम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाड्याब्धिसंशोषणवाढवाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् समाधिषट्क प्रदवैभवाभ्यां समाधिदान व्रतदीक्षिताभ्यां रमाध्वाङ्घ्रि स्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् स्वार्चापराणामखिलेष्टदाभ्यां स्वाहा सहायाक्ष दुरन्दराभ्यां स्वान्ताच भाव प्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्यां कामादिसर्प ब्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् इति श्री गुरुपादुका स्तोत्रम संपूर्णम्।